ईपीजी पाठशालायां भवतां समेषां स्वागतम्। अहं प्रभाकरप्रसादः श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे सहायकाचार्यपदे कार्यरतः। अद्य पाठस्य विषयः मानमेयोदय ग्रन्थे प्रत्यक्षानुमानप्रमाणयोः विवेचनम्। अयं ग्रन्थः मीमांसादर्शनेन सम्बद्धः इति पूर्वमेव उक्तम्। मीमांसादर्शनञ्च वेदवाक्यानां विचारमुखेन को धर्मः कथं लक्षणकः इति प्रतिपादनार्थं प्रवृत्तम् इत्युक्तम्। तर्हि वेदवाक्यानामेव विचारः अत्र कर्तव्यः। किमर्थं प्रमाणानां वा प्रमेयपदार्थानां वा विचारः क्रियते? तदर्थं न्यायशास्त्रं प्रमाणशास्त्रं प्रमेयनिरूपणपरं वैशेषिकशास्त्रम् इति प्रसिद्धमेव। अतः अत्र प्रमाणप्रमेयोः निरूपणस्य कः प्रसङ्गः, का सङ्गतिः इति जिज्ञासायाम् उच्यते। सत्यम् इदं मीमांसाशास्त्रं वेदवाक्यानां विचारार्थमेव प्रवृत्तम्। अतएव अथातो धर्मजिज्ञासा इति सूत्रकारेण धर्मेव विचार्यत्वेन प्रतिज्ञातः। तदनन्तरं द्वितीयसूत्रेण चोदनैव धर्मे प्रमाणम् इत्युक्तम्। यदि चोदनैव धर्मे प्रमाणं, चोदनाशब्दस्य अर्थः विधिवाक्यं, विधिः, विधेरेव प्रामाण्यं, तर्हि विधिवाक्यानामेव विचारः अत्र कर्तव्यः। किमर्थं? प्रमाणप्रमेयाणां विचारः क्रियते। अत्र उच्यते विधिवाक्यानां प्रामाण्यम् अद्यावधि न सिद्धं। विधिवाक्ये किमपि उक्तम् इति कथनेन धर्मस्य प्रामाण्यं न सिद्ध्यति। विधिवाक्यानां कथं प्रामाण्यम् इति, अथवा धर्मे विधिवाक्यस्यैव किमर्थं प्रामाण्यं? प्रत्यक्षादिप्रमाणानामपि प्रामाण्यं स्यात् इत्यादि प्रश्नानां समाधानार्थं सूत्रकारेरेव तस्य निमित्तपरिष्टिः इति प्रतिज्ञापूर्वकं धर्मस्य यत् प्रमाणं तस्य निमित्तमपि परीक्ष्यते इति वेदवाक्यानां प्रामाण्यविचारः कृतः। तत्प्रसङ्गे च औत्पत्तिकस्तु शब्दस्यार्थेन सम्बन्धः तस्य ज्ञानम् उपदेशः अव्यतिरेकश्चार्थे अनुपलब्धे तत्प्रमाणं बादरायणस्य अनपेक्षत्वात् इति सूत्रे वेदानां स्वतः प्रामाण्यं प्रतिपाद्यते। तत्र वेदानां स्वतः प्रामाण्यनिरूपणावसरे किं नाम प्रमाणम् इति प्रमाणस्य लक्षणमपि उक्तम्। औत्पत्तिकस्तु शब्दस्यार्थेन सम्बन्धः तस्य ज्ञानम् उपदेशः अव्यतिरेकश्च अनुपलब्धे अर्थे तत्प्रमाणम्। अत्र अनुपलब्धे अर्थे तत्प्रमाणम् इति कथनेन अनुपलब्ध अर्थस्य अबाधितस्य बोधकं ज्ञानमेव प्रमाज्ञानं तत्करणं प्रमाणम् अनपेक्षत्वात् तत् स्वतः एव प्रमाणानां प्रामाण्यम् इति सूत्रकारेरेव उक्तम्। अस्यैव विषयस्य प्रतिपादनार्थं समग्रः प्रथमः पादः प्रवृत्तः। तदाधारीकृत्य प्रवृत्तः अयं मानमेयोदयाख्यो ग्रन्थः प्रमाणप्रमेययोः विचारं प्रतिपादयते। अतः अत्र प्रमाणानां विचारस्य प्रसङ्गः अस्त्येव। तत्र प्रमाणानां विचारप्रसङ्गे आदौ सर्ववादिसम्मतत्वात् ज्येष्ठत्वाच्च प्रत्यक्षप्रमाणं निरूप्यते। आपामरं
प्रत्यक्षे किं प्रमाणम् इति सूक्तिः प्रसिद्धा। अतः प्रत्यक्षस्य प्रामाण्ये नास्ति काचन विप्रतिपत्तिः। अतः आदौ प्रत्यक्षस्यैव प्रामाण्यं प्रतिपाद्यते, तदनन्तरम् अनुमानस्य प्रामाण्यं प्रतिपाद्यते। अनुपश्चात्मानम् अनुमानम् उपजीव्योपजीवकसम्बन्धेन प्रत्यक्षप्रमाणनिरूपणानन्तरम् अनुमानप्रामाण्यं प्रतिपाद्यते। प्रमाणसामान्यलक्षणं लक्षणप्रमाणाभ्यां भवति वस्तुसिद्धिः इति न्यायेन प्रमाणस्यापि वस्तुत्वात् प्रमाणस्यापि लक्षणेनैव सिद्धिर्भवति इति प्रमाणलक्षणम् आदौ विविच्यते। तथा हि मानमेयविभागेन वस्तूनां द्विविधा स्थितिः, अतस्तदुभयं ब्रूमः श्रीमत्कौमारिलाध्वना। प्रमाकरणमेवात्र प्रमाणं तर्कपक्षवत् प्रमा चाज्ञाततत्त्वार्थज्ञानमेवात्र भिद्यते। प्रमाणं प्रमेयमिति वस्तुद्विविधमिह यदृश्यते तस्य स्वरूपं भाट्टप्रस्थानदिशा प्रतिपाद्यते इति प्रतिज्ञापूर्वकं मेयसिद्धेः मानाधीनत्वात् आदौ मानसिद्धिः उच्यते। तदर्थं प्रमाणलक्षणं चिन्त्यते। उक्तञ्च मानाधीना मेयसिद्धिर्मानसिद्धिश्च लक्षणात्। प्रमाकरणं प्रमाणमिति प्रमाणलक्षणं यथा तार्किकैः अङ्गीक्रियते तथा अत्रापि स्वीक्रियते। प्रमालक्षणं तु न्यायदर्शनोक्तं न स्वीक्रियते, तत्स्थाने लक्षणान्तरम् उच्यते। तदित्थम् अज्ञाततत्त्वार्थज्ञानं प्रमा। अत्र अज्ञातपदेन स्मृतीनाम् अनुवादानाञ्च प्रामाण्यं वार्यते। तत्त्वपदेन च भ्रमसंशयज्ञानानाम् अयथार्थज्ञानानां प्रामाण्यं वार्यते। एतल्लक्षणानुसारेण घटादिविषयकप्रत्यक्षादिप्रमाणानाम् अज्ञातघटादिविषयकयथार्थज्ञानजनकत्वेन प्रामाण्यं सङ्गच्छते। अत्र प्रमाणशब्दः प्रमापरः, यतः प्रमीयते इति प्रमाणम् इति भावे प्रमीयते अनेनेति प्रमाणम् इति करणेपि प्रमाणशब्दः प्रयुज्यते। अनेन लक्षणेन अर्थात् अज्ञाततत्त्वार्थज्ञानं प्रमेति लक्षणकरणेन यथार्थ अनुभवः प्रमा, अनुभवश्च स्मृतिव्यतिरिक्तं ज्ञानम् इति तार्किकाणां मतम्। अनुभूतिः प्रमाणं, स्मृतिव्यतिरिक्ता च संविदनुभूतिः इति मतञ्च प्राभाकराणां निरस्ते। तथा हि तार्किकैः यत्र यदस्ति तत्र तस्यानुभवः प्रमा, तद्वति तत्प्रकारकानुभवो वा इति प्रमालक्षणं स्वीकृतम्। अत्र लक्षणे अनुभवपदेन स्मृतीनां प्रामाण्यं वार्यते। तद्वति तत्प्रकारकेति विशेषणेन अयथार्थज्ञानानां भ्रमादीनां प्रामाण्यन्तु वार्यते। अनुवादानां प्रामाण्यस्य निवारकं किमपि विशेषणं न दृश्यते। अतः एतल्लक्षणाङ्गीकारे अनुवादानामपि प्रामाण्यं स्यात्। अनुवादानां प्रामाण्यस्वीकारे किं प्रयोजनमिति वक्तुं न शक्यते, यतः अर्थनिश्चयः व्यवहारो वा प्रमाणानां प्रयोजनं। लोके हि प्रमाणैरर्थनिश्चये जाते तदर्थं प्रवृत्तः तमर्थं प्राप्नोति। यथा चक्षुषा अयं घटः इति निश्चिते घटग्रहणार्थं प्रवृत्तः घटं प्राप्नोति। उक्तञ्च तार्किकैरेव प्रमाणतो अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् अर्थवत् प्रमाणम्। अनुवादेन तो नूतनार्थस्य निश्चयो न भवति, न वा तदर्थं प्रवृत्तिरुत्पाद्यते। अनुवादस्य प्रामाण्यस्य वारकस्य विशेषणस्य भावात् तल्लक्षणम् अनुवादेपि गच्छतीति अतिव्याप्तं भवति। अत्र तु भाट्टानां लक्षणे अज्ञातपदेन अनुवादे अतिव्याप्तिः वार्यते। अनुवादस्य प्रसिद्धम् उदाहरणम् अग्निर्हिमस्य भेषजम्। अस्य वाक्यस्य स्वार्थे प्रामाण्यं नास्ति। सूत्रकारे अपि औत्पत्तिकसूत्रे औत्पत्तिकस्तु शब्दस्यार्थेन सम्बन्धः तस्य ज्ञानम् उपदेशः अव्यतिरेकश्चार्थे अनुपलब्धे तत्प्रमाणं बादरायणस्यानपेक्षत्वात् इत्यत्र अनुपलब्धे अर्थे इत्यनेन अधिगतार्थबोधकानाम् अनुवादानाम् अप्रामाण्यं स्पष्टमेव उक्तम्। षष्ठाध्यायेपि अप्राप्ते शास्त्रम् अर्थवत् इति सूत्रभागेन अप्राप्तार्थबोधकत्वेनैव शास्त्रस्य प्रयोजनवत्वं बोधयता सूत्रकारेण अज्ञातार्थबोधकत्वेनैव प्रमाणानां प्रामाण्यं समर्थितम्।
प्राभाकराश्च सर्वं ज्ञानं यथार्थमिति वदन्तः अनुभूतिः प्रमाणम् इति प्रमालक्षणं वदन्ति। उक्तञ्च प्रकरणपञ्चिकायां प्रमाणमनुभूतिस्सा स्मृतेरन्या स्मृतिः पुनः पूर्वविज्ञातसंस्कारमात्रजं ज्ञानमुच्यते। तेषाम् अयमाशयः शुक्तिकायां रयतमिदमिति रयतार्थिनः या प्रवृत्तिर्दृश्यते सा अतत्त्वज्ञानमूला नास्ति। इन्द्रियाणां तत्त्वज्ञानजनकत्वस्वाभाव्यात्। इन्द्रियाणाम् अतत्त्वज्ञानजनकत्वमपि अस्ति इति स्वीकारे इन्द्रियेषु विश्वासो न स्यात्। दृश्यते च इन्द्रियेषु विश्वासः सर्वेषां प्रत्यक्षे किं प्रमाणम् इति लोके आपामरं प्रसिद्धेः। अतः इन्द्रियैः तत्त्वज्ञानमेव जन्यते इति वक्तव्यम्। एवं प्रमाणान्तराणाम् अनुमानादीनां तत्त्वज्ञानजनकत्वमेव वक्तव्यं। तदेवं प्रमाणलक्षणे अतत्त्वज्ञानव्यावर्तकस्य विशेषणस्य व्यर्थत्वात् अनुभूतिरेव प्रमा। शुक्तिकायां रयथार्थिनः प्रवृत्तिस्तु ग्रहणस्मरणयोः विषयोः अविवेकात्। अविवेको नाम भेदाग्रहः। तत्र इदमिति शुक्तिकायां पुरोदृश्यमानाया अनुभवः रयतमिति आपणस्थरयतस्य स्मरणं। दोषवशात् स्मरणे तद्रयतम् इति तत्तांशस्य लोपः। दोषादेव हि अनुभवस्य विषयस्य स्मरणस्य विषयस्य च भेदाग्रहात् अनुभवस्य विषयीभूतायां शुक्तिकायां रयतार्थिनः प्रवृत्तिः उपपद्यते। अत्र अनुभवात्मकं स्मरणात्मकम् इति च ज्ञानद्वयमपि यथार्थविषयकमेवेति अयथार्थविषयकं किमपि ज्ञानं नास्त्येव। अत्र उच्यते सर्वमपि ज्ञानं स्वविषये एव प्रवृत्तिं जनयति इति नियमात् इदं रयतम् इति सामानादिकरण्याच्च शुक्तिकायां रयतत्वेन भानं स्वीकार्यं। तदेव ज्ञानम् अयथार्थज्ञानं भ्रमपदवाच्यं रयतार्थिनः तत्र प्रेरयति। शुक्तिकाविषयक अनुभवस्य रयते प्रवृत्तिजनकत्वे स्वीक्रियमाणे ज्ञानं स्वविषयात् अन्यत्रापि प्रवृत्तिं जनयति इति क्वापि ज्ञाने विश्वासो न स्यात्। उत्सर्गतः चक्षुरादीनां यथार्थज्ञानजनकत्वं युक्तं। क्वचित् दोषात् अयथार्थज्ञानजनकत्वमपि अस्तीति स्वीकारे चक्षुरादिषु निर्दुष्टेषु विश्वासोऽपि संगच्छते। उक्तञ्च भट्टाचार्यैः उत्सर्गश्चापवादश्च सर्वत्रैवोपलभ्यते तत्र नोत्सर्गमात्रेण सर्वमेवावरुध्यते यो हि सामान्यदृष्टेन व्यवहारं निनीशति तृष्णाच्छेदो भवेत् तस्य मृगतृष्णा जलेरपि बाधितां मृगतृष्णां वा दृष्ट्वा हृद्गतोऽप्यसौ विप्रलम्बभयादेव न स्नानादिसमाचरेत्। तदेवम् अयथार्थज्ञानस्य स्वीकार्यत्वात् प्रमालक्षणे तद्व्यावर्तकं विशेषणम् अपेक्षते इति अज्ञाततत्त्वज्ञानं प्रमेतिलक्षणं निर्दुष्टम्। एतादृशप्रमाकरणत्वेन इन्द्रियादीनां प्रमाणत्वमपि युज्यते। अत्र भाट्टमते अयं विशेषः। ज्ञानेन विषये कश्चन अतिशयो जन्यते स च प्राकट्यम् इत्युच्यते। घटादिविषयकप्रमाज्ञाने तस्य च प्रमाकार्यत्वात् तदपि अर्थात् प्राकट्यमपि लक्षणया प्रमेत्युच्यते। तस्य च करणं प्रमात्मकं ज्ञानमेवेति प्रमापि प्रमाणं भवति। अतएव भाट्टाः फलप्रमाणवादिनः इति कथ्यन्ते। एतद् वैपरीत्येन बौद्धाः प्रमाणफलवादिनः। बौद्धमते ज्ञानं साकारं विषयाकारेण ज्ञानं प्रमाणं स्वाकारेण च प्रमैव फलम् इति एकत्रैव ज्ञाने प्रमाणस्य फलस्य च स्वीकारात्। उक्तञ्च श्रीभट्टाचार्यैः विषयेकत्वमित्यंस्तो यः प्रमाणं फलं वदेत् साध्यसाधनयोर्भेदो लौकिकस्तेन बाधितः। अत्र भट्टाचार्यैः एकस्मिन् ज्ञानाख्ये विषये प्रमाणफलयोः स्वीकारः साध्यसाधनयोर्भेदस्य लोके दर्शनात् नोचितः इति बौद्धमतं निराकृतं। भाट्टास्तु इतरवैदिकदर्शनवत् ज्ञानस्य निराकारत्वमेव इच्छन्ति। विशेषजिज्ञासां प्रति सामान्यज्ञानस्य हेतुत्वात् आदौ प्रमाणं किमिति प्रमाणसामान्यलक्षणम् उक्तम्। इदानीं प्रत्यक्षप्रमाणं विचार्यते। प्रत्यक्षप्रमाणं
श्री वाल्मीकि रामायणे रामषड्युक्तयो लोके याभिः सर्वोऽनुदृश्यते इति व्यवहारसाधकत्वेन षट्प्रमाणानि सन्ति इति उक्तं। पुराणं मानवो धर्मः सांगो वेदश्चिकित्सकम् आज्ञासिद्धानि चत्वारि न हन्तव्यानि हेतुभिः। अत्र पुराणपदेन इतिहासस्यापि अर्थात् रामायणभारतयोरपि ग्रहणम्। अतः एतत् स्मृतिवचनम् अनुसरद्भिः भाट्टैः षट्प्रमाणानि स्वीक्रियन्ते। प्रत्यक्षम्, अनुमानम्, उपमानम्, अर्थापत्तिः, अनुपलब्धिः इति तानि षट्प्रमाणानि। आदौ सर्ववादिसम्मतत्वात् ज्येष्ठत्वाच्च प्रत्यक्षप्रमाणं मानवीयोदयकार्यैः वियुच्यते। प्रत्यक्षप्रमाणम् इन्द्रियार्थसन्निकर्षजं प्रमाणं प्रत्यक्षम् इति प्रत्यक्षप्रमायाः लक्षणम्। यतः अत्र प्रमाणशब्दः प्रमावाचकः, तत्करणम् इन्द्रियं, तत्सन्निकर्षश्च प्रत्यक्षप्रमाणे। अत्र लक्षणे प्रमाणपदस्य अनुपादाने इन्द्रियार्थसन्निकर्षजभ्रमे अतिव्याप्तिः स्यात्। प्रमाणं प्रत्यक्षम् इत्येतावन्मात्रोक्तौ अनुमानादिप्रमाणान्तरेषु अतिव्याप्तिः स्यात्। अतः पदद्वयमपि सार्थकम्। इन्द्रियलक्षणं शास्त्रदीपिकायां भाट्टप्रस्थानस्यैव ग्रन्थे श्रीपार्थसारथिमिश्रैः इन्द्रियसामान्यलक्षणम् उक्तं। तदित्थं यत् संप्रयुक्ते विशदवभासञ्जानं जनयति तदिन्द्रियं। प्रकृतग्रन्थे तु चक्षुरादीन्द्रियाणां पृथक् पृथगेव लक्षणानि कृतानि। कनीनिकान्तर्गतं तेजः चक्षुः, जिह्वाग्रगः तोयांशः रसनं, घोणोदरे खितेरवयवः घ्राणं, सर्वाङ्गप्रसृताः वायवीयांशः त्वक्, कर्णोदरगतः आकाशः श्रवणं, तत्तद्देहावच्छेदेन कार्यकरम् आत्मभिन्नं विबुद्धव्यं मनः। सर्वाणि इन्द्रियाणि अतीन्द्रियाणीति अनुमानमेव इन्द्रियाणाम् अस्तित्वे प्रमाणम्। मनः रूपादिज्ञाने चक्षुरादिपरतन्त्रमिति यथा नैयायिकैः स्वीक्रियते तथा अत्रापि स्वीक्रियते। परन्तु न्यायदर्शने मनः अणुपरिमाणकं द्रव्यम्, अत्र तु परममहत्परिमाणकं विबुद्धव्यमिति विशेषः। सर्वाणि इन्द्रियाणि अप्राप्यकारीणि इति बौद्धाः, भाट्टास्तु सर्वाणि इन्द्रियाणि प्राप्यकारीणि इत्येव मन्यन्ते। प्राप्यकारीणि इत्युक्ते विषयेण सह यः स्वसम्बन्धः तं लब्ध्वैव ज्ञानलक्षणस्वकारजनकानि इत्यर्थः। सन्निकर्षः, सन्निकर्षो नाम सम्बन्धः, स च द्विविधः त्रिविधो वा, न तु तार्किकपक्षवत् षड्विधः। द्रव्यग्रहणे संयोगसन्निकर्षः, द्रव्यान्तररूपादिग्रहणे संयुक्ततादात्म्यसन्निकर्षः, रूपत्वादिग्रहणेपि संयुक्ततादात्म्यसन्निकर्षः, रूपत्वेन सह परम्परया द्रव्यतादात्म्यम् अस्तीति रूपत्वग्रहणे संयुक्ततादात्म्यसन्निकर्षः इति सन्निकर्षो द्विविध एवेति एकः पक्षः। अथवा रूपत्वग्रहणे संयुक्ततादात्म्यसन्निकर्षः, द्रव्ये रूपस्य तादात्म्यं, रूपे च रूपत्वस्य तादात्म्यम् इति पक्षान्तरम्। समवायसम्बन्धस्तु अत्र भाट्टमते नास्त्येव। समवायस्थाने तादात्म्यसम्बन्धः स्वीक्रियते। भेदसहिष्णुः अभेदस्तादात्म्यम्। शब्दस्य द्रव्यत्वमेव उल्लीक्रियते, अतः शब्दग्रहणे संयोग एव सन्निकर्षः। शब्दत्वग्रहणे तु संयुक्ततादात्म्यसन्निकर्षः। अभावश्च अनुपलब्धिप्रमाणगम्यः, अतः तदर्थं विशेषणविशेष्यभावसन्निकर्षो नापेक्षते। तदेवं संयोगसंयुक्ततादात्म्यसम्बन्धाभ्यां संयोगसंयुक्ततादात्म्यसंयुक्ततादात्म्यतादात्म्यसम्बन्धैर्वा प्रत्यक्षं भवति इति समवायादिसन्निकर्षविशेषाणाम् अपेक्षा नास्ति। तार्किकास्तु घटादिद्रव्याणां ग्रहणे संयोगसन्निकर्षः, घटगतरूपादीनां ग्रहणे संयुक्तसमवायसन्निकर्षः, रूपत्वादीनां ग्रहणे संयुक्तसंवेदसमवायसन्निकर्षः, शब्दत्वग्रहणे समवेतसमवायसन्निकर्षः, अभावग्रहणे विशेषणविशेष्यभावसन्निकर्षः इति षोडशसन्निकर्षः इति वदन्ति। प्राभाकरास्तु घटादिद्रव्यग्रहणे संयोगसन्निकर्षः, घटगतरूपादिग्रहणे संयुक्तसमवायसन्निकर्षः, शब्दग्रहणे समवायसन्निकर्षः इति त्रेधा सन्निकर्षः इति वदन्ति। तन्मते रूपत्वादिजातीनाम्
अभावातो शब्दत्वस्य अभावस्य च अनंगीकारातो सन्निकर्षत्रयेणैव कार्यं सिद्ध्यति। प्रत्यक्षभेदाः प्रत्यक्षं द्विविधं निर्विकल्पकं सविकल्पकं चेति। इन्द्रियसन्निकर्षानन्तरं द्रव्यादिस्वरूपमात्रावगाहि शब्दानुगमशून्यं सम्मुग्धं यज्ञानम् उत्पद्यते तत् निर्विकल्पकम्। निर्विकल्पकज्ञानानन्तरं शब्दस्मरणसहकृतं जात्यादिविशिष्टवस्तुविषयं यज्ञानम् उत्पद्यते तत् सविकल्पकम्। निर्विकल्पकं ज्ञानं नास्त्येवेति शाब्दिकाः। निर्विकल्पकमेव प्रत्यक्षं सविकल्पकज्ञानम् अप्रमाणमिति बौद्धाः। एतद्द्वयमपि लोकविरुद्धत्वात् न युक्तम्। प्रत्यक्षशब्दस्य पंकजादिवद् योगरूढतया निर्विकल्पक सविकल्पक प्रत्यक्षद्वयस्यापि बोधका इति ग्रन्थकारैः प्रत्यक्षस्वरूपं सपरिकरं निरूपितम्। इदानीम् अनुमानप्रमाणं निरूप्यते। प्रत्यक्षकार्यत्वाद् अनुमानस्य प्रत्यक्षप्रमाणनिरूपणानन्तरम् अनुमाननिरूपणं क्रियते। यद्यपि प्रत्यक्षप्रमाणनिरूपणानन्तरं शब्दोपमानादि प्रमाणानामपि निरूपणं प्राप्तं तथापि बहुवादिसम्मतत्वात् अनुमानमेव निरूप्यते इति युक्तम्। अनुमानलक्षणं व्याप्यदर्शनात् असन्निकृष्टार्थज्ञानम् अनुमानम्। अत्र असन्निकृष्टार्थो नाम अग्रहीतार्थः। यथा पर्वते धूमवत्वज्ञानात् वह्निमत्वज्ञानं। वह्निधूमयोर्मध्ये धूमः व्याप्यः वह्निः व्यापकः। धूमः यत्र वह्निरस्ति तत्रैव दृश्यते, यत्र वह्निर्नास्ति तत्र धूमो न दृश्यते। अतः धूमः वह्नेः बहिर्नास्तीति न्यूनदेशवृत्तिः व्याप्यः। वह्निश्च धूमात् बहिरपि अयोगोलके अंगारावस्थायां दृश्यते। अतः अधिकदेशवृत्तिः व्यापकः। अतः एतादृशस्य व्याप्यस्य धूमस्य दर्शनाद् असन्निकृष्टार्थस्य वह्निमत्वस्य ज्ञानम् अनुमानम्। अत्र अग्निसामान्यं यत्र यत्र धूमः तत्र तत्र अग्निरिति भूयो दर्शनेन ग्रहादौ व्याप्तिग्रहणकाले गृहीतमेव। पर्वतोऽपि प्रत्यक्षेण अवगतः। अग्निविशिष्टस्तु पर्वतो न केनापि अवगतः। अतः सः अनुमेयो भवति। तत्र च प्राप्ताप्राप्तविवेकेन सम्बन्धमात्रं प्रमेयमिति भाट्टमते विशेषः। यथा दध्ना जुहोति इति विशिष्टविषयोपि विधिः विशेषणमात्रपरो अभ्युपगतः तथा विशिष्टविषयमेव अनुमानं विशेषणविशेषयोस्तु प्राप्तत्वात् तयोः वन्यपर्वतयोः सम्बन्धमात्रे परिवस्यते। अनेन इदमपास्तं यद् गुरुमतानुयायिनः वदन्ति अनुमानं गृहीतग्राहकमेव प्रामाण्यन्तु अनुभूतित्वेन सिद्ध्यति इति। व्याप्तिः स्वाभाविकसम्बन्धो व्याप्तिः। स्वाभाविकत्वञ्च उपाधिरहितत्वं। तद्यथा धूमस्य वह्निना सह सम्बन्धः स्वाभाविकः। यतः धूमस्य कारणीभूतः अर्थात् हेतुः वह्निरेव। वह्निं विना धूमो नोत्पद्यते। परन्तु वह्नेः धूमेन सह सम्बन्धः स्वाभाविको नास्ति। यतः वह्नेः धूमजनने आर्द्रेन्धनसंयोगो अपेक्षते। अतः वह्नेः धूमेन सह सम्बन्धः आर्द्रेन्धनसंयोगप्रयुक्तः न तु स्वाभाविकः। अतः धूमः वह्नेरनुमापको भवति। वह्निस्तु धूमस्य नानुमापकः। अत्र आर्धेन्द्रसंयोगः उपाधिरित्युच्यते। ग्रन्थकारे अत्र उपाधे इदं लक्षणमुक्तं साधनाव्यापकत्वे सति साध्यसमव्याप्तः उपाधिः। धूमवत्वेन वह्निमत्वे साध्ये उपाधिर्नास्त्येव। वह्निमत्वस्य धूमत्वातिरिक्तस्य प्रयोजकस्य अभावात्। वह्निमत्वेन धूमवत्वस्य साध्ये तु आर्द्रेन्धनसंयोगः उपाधिः। यत्र यत्र आर्धेन्द्रसंयोगः तत्र तत्र धूमः, यत्र यत्र धूमस्तत्र तत्र आर्धेन्द्रसंयोगः इति धूमेन साध्येन समव्याप्तः आर्धेन्द्रसंयोगः। तप्तायः पिण्डे वह्निरस्ति आर्धेन्द्रसंयोगो नास्ति इति साधनस्य वह्नेः अव्यापकश्चेति आर्धेन्द्रसंयोगः उपाधिः। उदाहरणान्तरम् अग्निशोमीयहिंसा अधर्मः हिंसात्वात् बाह्यहिंसावत् इति अवैदिकानाम् अनुमाने निषिद्धत्वम् उपाधिः।
यत्र यत्र निषिद्धत्वं तत्र तत्र अधर्मत्वं यत्र यत्र अधर्मत्वं तत्र तत्र निषिद्धत्वम् इति निषिद्धत्वं साध्येन समव्याप्तं यागीय हिंसायाम् अर्थात् अग्निशोमीय हिंसायां हिंसात्वम् अस्ति निषिद्धत्वं नास्ति इति साधनस्य अव्यापकं चेति निषिद्धत्वम् अत्र उपाधिः। अतः हिंसात्वा अधर्मत्वयोः स्वाभाविकसम्बन्धाभावात् न व्याप्तिः, अतएव अनुमानमिदं न युक्तम्। अत्र उपाधिलक्षणे समव्याप्तमिति नापेक्षितं, साध्यव्यापकत्वे सति साधनाव्यापको उपाधिः इति तार्किका वदन्ति। मानवयोदये अत्र तार्किकोक्तलक्षणे पक्षेतरत्वस्य उपाधित्वं स्यात्, तेन च किमपि अनुमानं न सिद्ध्येत्, अतः लक्षणान्तरम् उपरि दर्शितं स्वीक्रियते। व्याप्तिश्च तर्कसहकृतभूयोदर्शनैः गृह्यते। यद्यत्र अग्निर्न स्यात् तर्हि धूमोऽपि न स्यादिति। तर्कस्य पञ्चाङ्गानि सन्ति, तानि व्याप्तिः, तर्काप्रतिहतिः, विपर्ययपर्यवसानम्, अनिष्टत्वम्, अननुकूलत्वमिति। उक्तञ्च व्याप्तिस्तर्काप्रतिहति अवसानं विपर्यये अनिष्टाननुकूलत्वे इति तर्काङ्गपञ्चकम्। अनुमानभेदाः। अनुमानं त्रिविधम्, अन्वयव्यतिरेकी, केवलान्वयी, केवलव्यतिरेकी चेति। पर्वतो वन्यमान् धूमात् इति इदम् अनुमानम् अन्वयव्यतिरेकी। यत्र यत्र धूमः तत्र तत्र अग्निः इति अन्वयव्याप्तेः, यत्र वन्यभावः तत्र धूमाभावः इति व्यतिरेकव्याप्तेश्च सत्वात्। ज्ञानं ज्ञानान्तरप्रकाश्यं वस्तुत्वात् घटवत् इदमनुमानं केवलान्वयी। अत्र यत्र यत्र वस्तुत्वं तत्र तत्र ज्ञानप्रकाश्यत्वमिति अन्वयव्याप्तिर्दृश्यते, परन्तु यत्र यत्र ज्ञानप्रकाश्यत्वाभावः तत्र तत्र वस्तुत्वाभावः इति व्यतिरेकव्याप्तिः वक्तुं न शक्यते। सर्वं ज्ञानं स्वप्रकाशं ज्ञानत्वात् इदमनुमानं केवलव्यतिरेकी। अत्र यत्र यत्र स्वप्रकाशत्वं नास्ति तत्र ज्ञानत्वमपि नास्ति यथा घटः इति व्यतिरेकव्याप्तिरस्ति, परन्तु यत्र यत्र ज्ञानत्वं तत्र तत्र स्वप्रकाशत्वम् इति अन्वयव्याप्तिः वक्तुं न शक्यते। यतः ज्ञानं सर्वमेव स्वप्रकाशं, ज्ञानात् अन्यत् किमपि स्वप्रकाशं नास्ति, अतः अनुमानमिदं केवलव्यतिरेकी। केवलव्यतिरेकी हेतुरेव अवीतहेतुः इत्युच्यते। एतद् केवलव्यतिरेक्यनुमानं भाट्टैः प्रायः न स्वीक्रियते। उक्तञ्च मानमेयोदये तञ्च कौमारिलाः प्रायो नेश्चन्ति व्यतिरेकिणं तस्थाने चाभिषिञ्चन्ति पंचमीं प्रमितिं पुनः। केवलव्यतिरेक्यनुमानस्थाने अर्थापत्तिप्रमाणं भाट्टाः प्रतिपादयन्ति। अनुमानं स्वार्थपरार्थभेदेनापि द्विविधं। स्वयमेव धूमादिकं दृष्ट्वा व्याप्तिस्मरणपूर्वकम् अनुमीयते यत् तत् स्वार्थानुमानं। परेषां बोधनाय यदनुमानम् उपस्थाप्यते तत् परार्थानुमानं। परार्थानुमाने वाक्यैः अर्थस्य बोधः कार्यते। परार्थानुमानस्य कति अवयवाः इत्यत्र सन्ति मतभेदाः। बौद्धाः उदाहरणम् उपनयः इति द्वावेव अवयवौ इति मन्यन्ते। तार्किकाः प्रतिज्ञा हेतुः उदाहरणम् उपनयः निगमनम् इति पञ्चावयवाः इति वदन्ति। भाट्टास्तु प्रतिज्ञा हेतुः उदाहरणम् इति त्रयः अवयवाः अथवा उदाहरणम् उपनयः निगमनमिति त्रयः इत्युभयतापि अवयवत्रयमेव युक्तमिति वदन्ति। उक्तञ्च तच्च पञ्चत्रयं केचिद् द्वयमन्येवयं त्रयम् उदाहरणपर्यन्तं यद्वोदाहरणादिकम् इति। अत्र पर्वतः अग्निमा इति प्रतिज्ञा, पक्षवचनं प्रतिज्ञा, धूमोत्वा इति हेतुः, साधनत्वस्य आवेदकं लिङ्गवचनं हेतुः। यो धूमवान् स अग्निमान् यथा महानसः व्याप्तिप्रदर्शनपुरस्सरं दृष्टान्ताविधानम् उदाहरणम्। अत्र प्रतिज्ञया निगमनं हेतुना उपनयः इति उभयमपि गतार्थं भवति। यतः धूमवांश्चायम् इति उपनयः सिद्धव्याप्तिकस्य पक्षे बोधनम् उपनयः, तस्माद् अग्निमान् इति निगमनं सहेतुकं पक्षस्य पुनर्वचनं निगमनम् इति उपनयः हेतुविषयकः व्याप्ते समन्वयस्य हेतावेव क्रियमाणस्य दर्शनात्। निगमनञ्च पक्षविषयकम् इति उक्तम्। अतः मानमेयोदयः अवयवत्रयमेव स्वीकरोति। अनुमानदोषाः। एतावता इदमुक्तं
अनुमाने पक्षः हेतुः दृष्टान्तश्चेति अवयवत्रयम् अपेक्षते। पक्षवचनं प्रतिज्ञा, अतः अनुमाने प्रतिज्ञाभासाः हेत्वाभासाः दृष्टान्ताभासा इति त्रेधा दोषाः सम्भवन्ति इति आभासत्रयस्य विस्तरेण विचारो अत्र ग्रन्थे कृतः। प्रतिज्ञाभासाः पक्षाभासा एव प्रतिज्ञाभासा उच्यन्ते। जिज्ञासितधर्मविशिष्टः पक्षो भवति यथा पर्वतो वन्यमान्, तत्र पक्षस्य विशेषणं सिद्धं चेत् सिद्धविशेषणः पक्षाभासो भवति। पक्षस्य विशेषणं बाधितं चेत् बाधितविशेषणः पक्षाभासो भवति। पक्षस्य विशेषणम् अप्रसिद्धं चेत् अप्रसिद्धविशेषणः पक्षाभासो भवति। पक्षवचनं प्रतिज्ञा, अतः पक्षाभासवचनं प्रतिज्ञाभासः इत्युच्यते। अतः त्रेधा प्रतिज्ञाभासाः सन्ति। वह्निः उष्णः इदं वचनं सिद्धविशेषणं प्रतिज्ञाभासस्य उदाहरणं। वह्निः अनुष्ण इदं वचनं बाधितविशेषणप्रतिज्ञाभासस्य उदाहरणं। खित्यङ्कुरादिकं सर्वज्ञकर्तृकम् इदं वचनम् अप्रसिद्धविशेषणप्रतिज्ञाभासस्य उदाहरणं। भाट्टमते सर्वज्ञः अप्रसिद्धः, अनुमानेन सर्वज्ञसिद्धिर्न भवति। वेदानाञ्च यागादिकर्मबोधने तात्पर्यमिति भाट्टैः स्वीकारात्। हेत्वाभासाः असिद्धो विरुद्धो अनेकान्तिको असाधारणश्चेति चत्वारः हेत्वाभासाः दुष्टहेतवः इति ग्रन्थे अत्र प्रतिपाद्यन्ते। यदि च असाधारणस्य अनेकान्तिके अन्तर्भावः एव युक्ता इति पक्षान्तरं स्वीक्रियते तदा त्रयेव हेत्वाभासाः इति ग्रन्थकाराणां मतम्। उक्तञ्च तस्मात् त्रेधा चतुर्धा वा हेत्वाभासा व्यवस्थिताः। असिद्धः असिद्धहेतवश्च स्वरूपासिद्धः व्याप्यत्वासिद्धः सम्बन्धासिद्धः इति नैकविधाः। तत्र बुद्धो मोहरहितः सर्वज्ञत्वा इत्यत्र सर्वज्ञत्वरूपस्य हेतुस्वरूपस्यैव सिद्धत्वात् स्वरूपासिद्धो हेतुः। क्रतुहिंसा अधर्मः हिंसात्वा इत्यत्र व्याप्त्यभावाद् व्याप्यत्वासिद्धः। शब्दो अनित्यः चाक्षुत्वा पक्षसम्बन्धाभावात् सम्बन्धासिद्धः। विरुद्धः साध्यविपरीतव्याप्तः साध्यस्वरूपविरुद्धः विरुद्धहेतुः, यथा शब्दो नित्यः कृतकत्वात्। अनेकान्तिकः व्यभिचारयुक्तो हेतुः अनेकान्तिकः इत्युच्यते। व्यभिचारश्च साध्याभावद् वृत्तिः, यथा अनित्यः शब्दः प्रमेयत्वा इति। अयमेव हेतुः साधारण इत्यपि कथ्यते। असाधारणः सति सपक्षे पक्षमात्रवृत्तिः असाधारणः, यथा नित्या भूः गन्धवत्वात्। अत्र भूः पक्षः, नित्यत्वं साध्यं, गन्धवत्वं हेतुः। गन्धवत्वं पक्षे भुवि एव अस्ति इति हेतुः असाधारणः। अत्र ग्रन्थे प्रकरणसमस्य तार्किकैः स्वीकृतस्य एतत् चतुर्ष्वेव अन्तर्भावः उच्यते। बाधितस्य हेतोः प्रतिज्ञाभासे अन्तर्भावः स्वीक्रियते। दृष्टान्ताभासाः साधर्म्यवैधर्म्यभेदेन अयं द्विविधः। तत्र यो यो धूमवान् सो अग्निमा यथा महानसः इदं साधर्म्यदृष्टान्ताभासस्य उदाहरणं। यो अग्निमान् न भवति स धूमवान् न भवति यथा जलम् इदं वैधर्म्यदृष्टान्तस्य उदाहरणम्। एवं ग्रन्थोक्ताः अनुमानदोषाः विवेचिताः। एवं सपरिकरम् अनुमानप्रमाणम् अत्र निरूपितम्। सम्प्रति विषयसङ्ग्रहः उपस्थाप्यते। अस्मिन् पाठे प्रत्यक्षप्रमाणम् अनुमानप्रमाणम् इति प्रमाणद्वयं किं लक्षणं, के अवयवाः अत्र सन्ति इति सर्वं सपरिकरं विवेचितम्। आदौ प्रमाणसामान्यलक्षणं विचारितं, यतः सामान्यज्ञानं विना विशेषे जिज्ञासा न भवति। प्रमाणसामान्यलक्षणं प्रमाकरणं प्रमाणम् इत्यत्र नास्ति वैदिकदर्शनेषु मतभेदः। प्रमालक्षणे तावत् मतभेदत्रयं दृश्यते। एकः मतविशेषः तार्किकाणां यथार्थानुभवः प्रमा। द्वितीयः मतविशेषः प्राभाकराणाम्
अनुभूतिः प्रमा। तृतीयं मतमिदं भाट्टानाम् अज्ञाततत्त्वार्थज्ञानं प्रमा। एतद् मतत्रये को विशेषः इति चेत् प्रथममते अनुवादानां प्रामाण्यम् अङ्गीकृत्य यथार्थ अनुभव प्रमः इति तार्किकैः लक्षणं क्रियते। प्राभाकराणां मते अयथार्थज्ञानमेव नास्ति, अतः तन्मते अनुभूतिः प्रमा इति प्रमालक्षणं स्वीक्रियते। भाट्टैस्तावत् मतद्वयमेतद् न स्वीकुर्वन्ति, यतः अनुवादानां प्रामाण्यं भाट्टैः न स्वीक्रियते। अनुवादानां प्रामाण्यस्वीकारे का हानिः इति चेत् अग्निहोत्रं जुहुयात् स्वर्गकामः इति वाक्येन अग्निहोत्रहोमः विहितः, तदनन्तरं पुनः दद्ना जुहोति पैसा जुहोति इत्यादीनि बहूनि वाक्यानि श्रूयन्ते। यदि अनुवादानामपि प्रामाण्यम् अस्ति तदानीम् अग्निहोत्रहोमः प्रथमेन वाक्येन विहितः, दधिगुणकः होमान्तरं द्वितीयेन वाक्येन विधीयते, एवं बहूनां होमानां विधानं स्यात्। अतः अनुवादानां प्रामाण्यं नास्ति, यतः प्रथमवाक्ये होमः विधीयते, द्वितीयवाक्ये तु होममुद्दिश्य गुणमात्रं विधीयते इति स्वीक्रियते। अतः एतद्विचारस्य भाट्टानां कृते अपेक्षितत्वात् मीमांसादर्शने कर्मभेदविचारे एतद्विचारस्य कृतत्वात् अनुवादानां प्रामाण्यं नाङ्गीक्रियते। तार्किकैः पर्वतो वन्यमान् इत्यनुमानम् इति स्वीक्रियते। भाट्टैस्तु प्राप्ताप्राप्तविवेकेन सम्बन्धांशे अनुमानं पर्यवस्यते इति वदन्ति। यतः तत्र पर्वतो वन्यमान् इत्यत्र पर्वतः प्रत्यक्षेण ज्ञातः, वह्निरपि ज्ञात एव, परन्तु सम्बन्धः केनापि न ज्ञातः। अतः स सम्बन्धः अनुमानस्य विषयः। अतः अग्रहीत वन्यपर्वतयोः सम्बन्धग्राहकत्वेन अनुमानस्य प्रामाण्यं। प्राभाकरास्तु अनुमानं गृहीतग्राहकमेव, तथापि अनुभूतिः प्रमा इति प्रमालक्षणस्य स्वीकारात् अनुमानस्य प्रामाण्यं सङ्गच्छते इति वदन्ति। तदत्र निराक्रियते। तदनन्तरम् अनुमाने द्वैविध्यं, स्वार्थानुमानं परार्थानुमानं। तत्र परार्थानुमाने अवयवविषये मतभेदाः सन्ति। तन्मध्ये भाट्टाः अवयवत्रयं स्वीकुर्वन्ति, बौद्धाः अवयवद्वयं, तार्किकास्तु अवयवपञ्चकं स्वीकुर्वन्ति। प्रतिज्ञा, हेतुः, उदाहरणम्, उपनयः, निगमनम् इति पञ्चावयवेषु प्रतिज्ञा, हेतुः, उदाहरणम् इति अवयवत्रयं भवतु, अथवा उदाहरणम्, उपनयः, निगमनम् इति अवयवत्रयं भवतु। सर्वतापि अवयवत्रयेणैव अनुमानं सिद्ध्यति इति भाट्टानाम् आशयः। अनुमानदोषाः। अनुमाने प्रतिज्ञाभासाः, हेत्वाभासाः, दृष्टान्ताभासाः, त्रिविधाः दोषाः सम्भाविताः इति तेषामपि विचारः अत्र कृतः। एवं सपरिकरम् अनुमानस्य प्रपञ्चः, प्रत्यक्षप्रमाणस्य प्रपञ्चः अस्मिन् पाठे कृतः। अग्रे अग्रिमपाठे शब्दोपमानयोः विवेचनं भविष्यति। अतः धन्यवादाः इत्युक्त्वा विरमामि।